इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्याः वार्ताः। स्वदेशिक विनिर्माण संवर्धयितुं प्रोत्साहयितुं च वैद्युतिकीयवाहननीतिः समारब्धा। प्रशासनेन वैकल्पिक ऑटो ईंधन एथेनॉल 100 इति समुद्घाटितम्। केन्द्रीय मन्त्री पीयूष गोयलः यथार्थ समयस्य सूचनां सांगणिक सुरक्षां च वर्धयितुं राष्ट्रिय समय नियमस्य उद्घाटनं कृतवान्। विदेश मन्त्रालयेन हैती इत्यत्र प्रचल्यमानं घटनाक्रमम् अवलोक्य अहोरात्रिं यावत् नियन्त्रणकक्षः संस्थापितः। अपि च बैडमिण्टन प्रतिस्पर्धायाम् अद्य रात्रौ भारतीय क्रीडकः लक्ष्यसेनः मलेशियायाः लीजी जिया इत्यनेन सह ऑल इंग्लैंड ओपन चैम्पियनशिप प्रतिस्पर्धायाः प्रागुपान्त्यचक्रे स्पर्धिष्यति। अथ वार्ताः विशदीकृत्य। विद्युद् वाहनानां स्वदैशिक विनिर्माण प्रोत्साहयितुं वर्धयितुं च केन्द्रसर्वकारेण विद्युद् वाहननीतेः आरम्भः विहितः। विद्युद् वाहने निवेशम् आकर्षयितुं नीतिः उद्दिश्यते। नीतिः भारतीय उपभोक्तॄन् नूतन प्रौद्योगिक्यां प्रवेशाय अपि च मेक इन इंडिया भारते निर्मितम् इत्युपक्रमं सुनिश्चीकरिष्यति। ईवी चालकानां मध्ये स्वस्थ प्रतिस्पर्धां प्रवर्धयित्वा नीतेः उद्देश्यम् उत्पादनस्य परिमाणस्य अर्थव्यवस्थायाः संवर्धनं वर्तते। अपक्वतैलस्य आयातं न्यूनीकर्तुं, व्यापारे हानिः न्यूनीकर्तुं, वायुप्रदूषणं न्यूनीकर्तुं च अस्य उपक्रमस्य उद्देशानि सन्ति। यद्यपि उद्योगक्षेत्रैः न्यूनतमः 50,100 कोटिरूप्यकाणां निवेशः करणीयः भविष्यति, तथापि अधिकतम निवेशस्य सीमा निर्धारिता नास्ति। उद्यमक्षेत्राणां समीपे निर्माणसौविध्यानां स्थापनायै विद्युद् वाहनानां व्यावसायिकोत्पादनम् आरम्भणाय 3 वर्षाणि यावत् समयो भविष्यति। प्राकृतिक वायु मन्त्री हरदीप सिंह पुरी अद्य नवदिल्ल्याः वैकल्पिक ऑटो ईंधनम् इथेनॉल 100 समुद्घाटितवान्। श्रीपुरिणा निगदितं यत् इथेनॉल 100 एतादृशं हरित ईंधनं यस्योपरि प्रधानमन्त्रिणा श्रीमोदिना ध्यानं प्रदत्तम् आसीत् तत् सम्प्रति देशस्य आर्थिकवृद्धिं स्थापयितुं महत्त्वपूर्ण भूमिकां निभालयिष्यति। अनेन ईंधनेन ग्रीन हाउस इत्याख्यस्य वायूनाम् अल्पोत्सर्जनं करिष्यति, अपि च वायुपरिवर्तनस्य, जलवायुपरिवर्तनस्य उत वा प्रभावान् न्यूनीकर्तुं वायुगुणवत्तायां च संशोधनाय साहाय्यं करिष्यति। केन्द्रीय उपभोक्तृ विषयक मन्त्री पीयूष गोयलः अद्य मुम्बईनगरे भारतीय मानक समयस्य प्रसाराय राष्ट्रिय समय नियमस्य उद्घाटनं विहितवान्। अयं नियमः मिलीसेकेण्ड् मितात्मकस्य समयस्य प्रतिबद्धतां सूचनां प्रकटिष्यति, सांगणिक सुरक्षामपि संवर्धयिष्यति। जनाः time.nplindia.in उत वा time.nplindia.org इत्यनेन माध्यमेन अस्य प्रयोगं कर्तुं शक्नुवन्ति। भारतीय जनता पार्टीति दलस्य वरिष्ठनेता प्रधानमन्त्री च नरेन्द्र मोदी अद्य केरलराज्यस्य पतनमतिट्टा जनपदे लोकसभा निर्वाचन प्रचार कार्यक्रमे भागं भजितवान्। श्रीमोदिना पतनमतिट्टा मवेलिक्कारा इत्यनयोः लोकसभा क्षेत्रेषु एनडीए इत्यस्य प्रत्याशिनाम् अभियाने ध्यानं केन्द्रयित्वा 1,00,000 कार्यकर्तारः सम्बोधिताः। श्रीमोदिना कथितं यत् भाजपादलम् आगामि लोकसभानिर्वाचने केरलात् आसनं विजेष्यति। एतदनन्तरं प्रधानमन्त्री श्वः जनपदे जनसभाम् एकां सम्बोधनाय नगरकुमुलनगरं सम्प्राप्स्यति। जनसभानन्तरं प्रधानमन्त्री तेलंगानाराज्याय प्रस्थास्यति। अस्माकं वार्ताहरः सूचितवान् यत् प्रधानमन्त्री सार्वजनिकोपवेशनानां सम्बोधनाय सोमवासरे मंगलवासरे च सेलम कोयम्बटूर नगरे प्रति गच्छेत्। एतदनन्तरं श्रीमोदी श्वः कर्णाटकराज्यं प्रति यास्यति, यत्र असौ सोमवासरे कलबुर्गी शिवमोग्गा स्थलयोः सार्वजनिकजनसभां सम्बोधयिष्यति। 5 वर्षाणाम् अनन्तरं तेलुगुदेशं पार्टीति दलं
साम्प्रतिके समये NDA इत्यस्मिन् दले समाविष्टम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूस् ऑन् AIR इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। अद्य तमिलनाडुराज्ये एकां जनसभां सम्बोधयन् प्रधानमन्त्री प्रोक्तवान् यत् शासनारूढाय भाजपेति दलाय अशेषे हि देशे समर्थनं तमिलनाडुराज्यात् समारब्धम्। असौ कन्याकुमारीनगरस्य अगस्त्येश्वरं स्थले एकां सार्वजनिक जनसभां सम्बोधयन् 1990-तमवर्षस्य कन्याकुमारीतः कश्मीरं यावत् यात्रामपि स्मारितवान्। देशस्य विकासे बाध्यकारी प्रवञ्चनानामपि उल्लेखं कुर्वन् प्रधानमन्त्री समुदीरितवान् यत् गठबन्धने समाविष्टानि दलानि कदापि जनकल्याणं न वाञ्छितानि। प्रधानमन्त्री अकथयत् यत् तमिलनाडोः अभिज्ञानप्रतीकरूपेण सेंगोल इति संसदि संस्थापितम्। तेनोक्तं यत् भारतीयजनतापार्टीति दलस्य प्रशासनेन 63,100 आधारभूत विकासात्मकपरियोजनाः अपि प्रचालिताः। विदेशमन्त्रालयेन हैती इत्यत्र जायमानं घटनाक्रमम् अवलोक्य 24-होरात्मकस्य प्रचल्यमाणस्य नियन्त्रणकक्षस्य स्थापना कृता। निरीक्षणकक्षस्थितिं निरीक्ष्य सूचनां सहायतां च प्रदास्यति। अद्य नवदिल्ल्यां वार्ताहरैः अनेन प्रवदता मन्त्रालयस्य प्रवक्त्रा रणधीर जयसवालेन उक्तं यत् डोमिनिकन गणराज्ये सेंटो डोमिनिगो नगरे भारतीयदूतावासेन एकस्य आपत्सहयोगस्य स्थापना कृता अस्ति। नियन्त्रणकक्षस्य सम्पर्कं विवरणम् अस्ति 1-8001118797 इति। वाट्सएप संख्या अस्ति 9968291928 इति। वित्तमन्त्रिणा निर्मला सीतारमण इत्यनया निम्नस्तरं प्राप्तुं क्षेत्रान्तरेषु संशोधनानां कृते केन्द्रराज्ययोः स्थानीयनिकायानां च मध्ये अधिकसमन्वयस्य आवश्यकतायाः उपरि बलं प्रदत्तवती। अद्य एकस्मिन् निजवार्ता प्रवाहिकायाः कार्यक्रमे सीतारमणः प्रोक्तवती यत् जनेभ्यः आधारभूतसौविध्यप्रदानेन सशक्तीकरणेन च स्वयमेव अधिकाराणां मान्यतां सम्भविष्यति। मन्त्रिणा प्रकाशितं यत् प्रत्यक्ष वैदेशिक निवेश प्रवाहस्य वर्तमानरुचिः शीर्षस्थाने अस्ति, अपि च अस्याः इतोपि अग्रे गन्तुम् आशा अपि अस्ति। सा अवोचत् यत् स्वदैशिक सञ्चनाय, उपभोक्तृव्ययः संवर्धनाय च सर्वकारेण विविधाः योजनाः अपि प्रचालिताः। श्री ज्ञानेशकुमारः डॉक्टर सुखबीर सिंह सिन्धु इत्येतौ अद्य भारतनिर्वाचनायोगस्य निर्वाचनायुक्तरूपेण पदभारं स्वीकृतवन्तौ। मुख्यनिर्वाचनायुक्तेन श्री राजीवकुमारेण निर्वाचनसदने नवनियुक्ताभ्यां निर्वाचनायुक्ताभ्याम् आगामि 12 सप्ताहाः व्यस्ताः समाह्वानयुताः भविष्यन्ति। श्री राजीवकुमारेण अस्मिन् ऐतिहासिकसमये भारतीयनिर्वाचनायोगे उभयोः निर्वाचनायुक्तयोः नियुक्तेः महत्त्वे बलं प्रदत्तम्। सम्प्रति भारतनिर्वाचनायोगः विश्वस्य बृहत्तमे लोकतन्त्रे 24,200 सामान्यनिर्वाचनाय पूर्णरूपेण सज्जो वर्तते। निर्वाचनायुक्तयोः नियुक्तिसम्बद्धा मार्च मासस्य 14 दिनाङ्के राजपत्रे प्रकाशितम् आसीत्। निर्वाचनायोगः श्वः लोकसभा निर्वाचनकार्यक्रमं सम्बोधयिष्यति। नवदिल्ल्याः विज्ञानभवने श्वः मध्याह्ने निर्वाचनातिथीनां समुद्घोषणा कुर्यात्। बैडमिण्टन् प्रतिस्पर्धायाम् अद्य रात्रौ भारतीयक्रीडकः लक्ष्यसेनः मलेशियायाः लीजी जिया इत्यनेन सह ऑल इंग्लैंड ओपन चैम्पियनशिप प्रतिस्पर्धायाः प्रागुपान्त्यचक्रे स्पर्धिष्यति इति वार्ताः।